अंबा नवमणिमाला अथवा आर्यानवकं। वाणीं जितशुकवाणीं मलिं कुलवेणीं भवाम्बुधिद्रोणीं वीणाशुकशिशुपाणीं नतगीर्वाणीं नमामि शर्वाणीं कुवलयदलनीलाङ्गीं कुवलयरक्षैकदीक्षिता पाङ्गीं लोचनविजितकुरङ्गीं मातङ्गीं नौमि शङ्करार्दिङ्गीं कमला कमलजकान्ताकर सारसदत्तकान्तकर कमलां करयुगलविधृतकमलां विमलां कमलाङ्गचूडसकलकलां सुन्दरहिमकरवदनां कुन्दसुरदनां मुकुन्दनिधिसदनां करुणोज्जीवितमदनां सुरकुशलाय सुरेशुकृतकदनाम् अरुणाधरजितबिम्बां जगदम्बां गमनविजितकादम्बां पालितसुजनकदम्बां पृथुलनितम्बां भजे सहेरम्बां शरणागतजनभरणां करुणावरुणालयां नवावरणां मणिमयदिव्याभरणां चरणाम्बोजातसेवकोद्वरणां तङ्गस्तनजितकुम्भां कृतपरिरम्भा शिवेन गृहडिम्बां दरितशुम्भनिशुम्भां नर्तितरम्बां पुरोविगतदभ्यां नतजनरक्षादीक्षां प्रत्यक्षदैवताध्यक्षां बाहीकृतहर्यक्षां क्षपितविपक्षां सुरेषु कृतरक्षां धन्यां सुरवरमन्यां हिमगिरिकन्यां त्रिलोकमूर्धन्यां विहृतसुरद्रुमवन्यां वेद्मि विना त्वां न देवता स्वान्यां एतां नवमणिमालां पठन्ति भक्तेः ये पराशक्त्याः तेषां वदेन सदेन नृत्यति वाणी रमा च परममुदा पातय वा पाताले स्थापय वा सकलभुवन साम्राज्ये मातस्तव पदयुगलं नाहि मुञ्चामि नैव मुञ्चामि इति अम्बा नवमणिमाला समाप्ता।